सकलास्तुति मेधो हरिश्वर स्तुत्यं विकर्त्रीं विंध्यभूधरे हार प्राणेश्वरीं वंदे हंत्रीं विबुध विदृशम् अभ्यर्थनेन सरसीरुह संभवस्य त्यक्तवोदित भगवदक्षि विधानलीलम् विश्वेश्वरी विपद पागमने पुरस्तात् माता ममस्तु मधुकैट भयोर्निहंत्री प्रनिर्जरेषु निहतैर्निज शक्तिरेषैः एकी भावाद्धिरुदिताखिलोक गुप्यैः संपन्न शस्त्र निकराचतुदयुथस्थैः माता नमस्तु महिषंतकरी पुरस्तात् विश्वेश्वरीति महिषंतकरीति यस्या नारायणीत्यपि च नामभिरंकितानि सूक्तानि पंकज भुवाच सुरार्षिभिश्च दृष्टानि पावकमुखैश्च शिवं भजेतम् उत्पत्ति दैत्यहननस्तवनात्मकानि संरक्षकण्यखिल भूतहिताय यस्याः सूक्तान्यशेष निगमान्त विदः पठन्ति तं विश्वमात विश्वमातरमचस्रमभिष्टविन्दि देवै प्रचित्य पुनरुत्थित शुम्भमुख्यैः दुर्भिक्षघोर समयेन चकारितासु आविष्कृता चकदरिशुन्रूपभेदा तैरम्बिका समभिरक्षतु मम विपद्यः सुक्तां यदीयमरविन्दभवादिदृष्टम् आवर्त्य देव्यनुपदं सुरथः समाधिः वाव्यवापदुरभीष्टमनन्यलभ्यां तामादिदेवतरुणीं प्रणमादिदेवीं माहिष्मतीतनुभवं चरुरुं च हन्तु माविष्कृतैरचरसादवितारभेदैः अष्टादशापतनवाः कत्कोटिसंख्याय अम्बा सदा रक्षतु मम विपद्यः एतच्चरित्रमिखिलं लिखितं हि यस्य सम्पूजितं सदन एव निवेशितं वा दुर्गं च तारयति दुस्तरमप्यशेषां श्रियः प्रयच्छति च सर्वमुमं भजेत यत्पूजनस्तु नमस्कृतिभिर्भवन्ति प्रीताः पितामहरमेशहरस्त्रयोऽपि तेषामपि स्वगुणैर्तदतिं विपुंषि तामीश्वरस्य धरुणीं शरणं प्रपद्ये कान्तारमध्य दृढलग्नतया वसन्तामग्नश्च वैरज्जलेरिपुपिश्च रुद्धः यस्य प्रपद्यचरणौ विपदस्तरन्ति सा मे सदस्तु हृदि सर्वजगत्सवित्री बन्धे वधे महति मृत्युभये प्रसक्ते वित्तक्षये च विविधेयमहोपतापे यत्पादपूजनमिह प्रतिकारमहु सा मे सदस्तजननी शरणं भवानी बाणासुरप्रहितपन्नकबन्धमोक्षः तत्बाहुपाद दर्पदलनाडुशया च योगः प्रद्युम्निनादृतमलभय यत्प्रसादात्
Same Shiva Sakalam Apyashubham Kshinotu Baba Pulastatanaya Punaruthitomam Adiyati Kartumam Adiyati Kartumaya Magadaitya Ditam Yatsevane Namakayam Indriyavatam Tamadi devatarunim sharanam gatosmi Yadhyanacham sukhamavapyamanam tapunyaihi Sakshattam achyuta parigraham ashvavapuhu Gopangana kilaya darchana punyamatrat Same sada bhagavati bhavatu prasanna Ratrim prapadya iti mantra vidak prapanna Utbodhyam rityuvati manya phalai pralobhya Utva chatad vimukhatam pratanam nayantim Akasham adhi jananim jagatam bhajetam Deshakale shudushteshu Durga chandra kalastutihi Sandhyayorana sandheya sarvapadini vrittaye Iti Shri Madhapaya Dikshita Virachitat Durga Chandra Kalastutihi Samapta